अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः श्रीगुरुभ्यो नमः हरिः ॐ प्रसुग्मन्ताधियसानस्य प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिः वरेभिर्वराम् अभिषु प्रसीदत सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत वरेभिर्वरागुम् अभिषु प्रसीदत सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत ता क्यों दीर्घ करते हैं प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयम् उभयं जुजोषति जुजोषति यत् सौम्यस्य यत् सौम्यस्यान्धसो बुबोधति अस्माकमिन्द्र उभयं जुजोषति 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 यत् सौम्यस्यान्धसो बुबोधति प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति प्रसुग्मन्ताधियसानस्य सक्षिणिभरेभिर्वरागुम् अभिषु प्रसीदत
अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति अनृक्षरार्भवः सन्तु अनृक्षरारुभवः सन्तु अनृक्षरारुभवः सन्तु अनृक्षरारुभवः सन्तु सन्तु पन्था एभिः सन्तु पन्था येभिः सन्तु पन्था येभिः सन्तु पन्था येभिः येभिः सखायो येभिः सखायो येभिः सखायो येभिः सखायो सखायो यन्ति नो वरेयम् सखायो यन्ति नो वरेयम् सखायो यन्ति नो वरेयम् सखायो यन्ति नो वरेयम् पन्था येभिः सखायो यन्ति नो वरेयम् पन्था येभिः सखायो यन्ति नो वरेयम् पन्था येभिः सखायो यन्ति नो वरेयम् अनृक्षरार्भवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् पंथा एक आधा फ्रैक्शन समझ देना ये है ना आगे इसलिए समर्यमा संभगो समर्यमा समर्यमा संभगो समर्यमा संभगो समर्यमा संभगो समर्यमा संभगो नो निनीयात् समर्यमा संभगो नो निनीयात् समर्यमा संभगो नो निनीयात् समर्यमा संभगो नो निनीयात् नो निनीयात् संजास्पत्यम् नो निनीयात् संजास्पत्यम् नो निनीयात् संजास्पत्यम् नो निनीयात् संजास्पत्यम् संजास्पत्यगुं सुयममस्तु देवाः संजास्पत्यगुं सुयममस्तु देवाः संजास्पत्यगुं सुयममस्तु देवाः संजास्पत्यगुं सुयममस्तु देवाः समर्यमा संभगो नो निनीयात् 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 संजास्पत्यगुं सुयममस्तु देवाः अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् समर्यमा संभगो नो निनीयात् संजास्पत्यगुं सुयममस्तु देवाः अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् समर्यमा संभगो नो निनीयात् संजास्पत्यगुं सुयममस्तु देवाः अनृक्षरारुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् समर्यमा संभगो नो निनीयात् संजास्पत्यगुं सुयममस्तु देवाः प्रसुग्मन्ता
सुग्मन्ता धियसागस्य सक्षिणिवरेभिर्वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति अनक्षरारुभवस्तं तुबन्थायेभिः सखायो यन्ति नो वरेयम् समर्यमासंभगो नो निनीयात् सञ्जास्पत्यगुं सुयममस्तु देवाः अभ्रातृघ्नीम् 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 घ्रीं दीर्घ है प्लुत करते ग्रीम ऐसा वरुणापतिघ्नीम् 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 वरुणापतिघ्नीं बृहस्पते वरुणापतिघ्नीं बृहस्पते वरुणापतिघ्नीं बृहस्पते वरुणापतिघ्नीं बृहस्पते अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीम् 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 इन्द्रापुत्रघ्नीं लक्ष्म्यन्ताम् इन्द्रापुत्रघ्नीं लक्ष्म्यन्ताम् इन्द्रापुत्रघ्नीं लक्ष्म्यन्ताम् इन्द्रापुत्रघ्नीं लक्ष्म्यन्ताम् लक्ष्म्यन्तामस्यै सभितुः सुवः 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 इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः अनक्षरानुभवः सन्तु पन्था येभिः सखायो यन्ति नो वरेयम् समर्यमासंभगो नो निनीयात् सञ्जास्पत्यगुं सुयमस्तु देवाः अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सभितुः सुवः अघोरचक्षुरपतिघ्न्येधि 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 शिवा पशुभ्यः शिवा पशुभ्यः शिवा पशुभ्यः
शिवा पशुभ्यः सुमनाः सुवर्चाः सुमनाः सुवर्चाः सुमनाः सुवर्चाः सुमनाः सुवर्चाः अघोरचक्षुरपतिघ्न्येधिशिवा पशुभ्यः सुमनाः सुवर्चाः अघोरचक्षुरपतिघ्नेधिशिवा पशुभ्यः सुमनाः सुवर्चाः अघोरचक्षुरपतिघ्नेधिशिवा पशुभ्यः सुमनाः सुवर्चाः अघोरचक्षुरपतिघ्नेधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसूर्देवकामाः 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 स्यो नाशन्नो भव स्यो नाशन्नो भव स्यो नाशन्नो भव स्यो नाशन्नो भव भवा कितनी देखने बाद दिखा करते हैं सब जगह में ऐसा ही करते हैं जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे अघोरचक्षुरपतिघ्न्यधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे अघोरचक्षुरपतिघ्नेधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे अघोरचक्षुरपतिघ्नेधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे अभ्रातघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सवितुः सुवा अघोरचक्षुरपतिघ्नेधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसूर्देवकामास्यो नाशन्नो भवद्विपदेशं चतुष्पदे इदमहंया त्वयि इदमहंया त्वयि इदमहंया त्वयि इदमहंया त्वयि त्वयि पतिघ्न्या लक्ष्मीः त्वयि पतिघ्न्यलक्ष्मीः त्वयि पतिघ्न्यलक्ष्मीः त्वयि पतिघ्न्यलक्ष्मीः त्वयि पतिघ्न्यलक्ष्मीः लक्ष्मीस्तान् निर्दिशामि लक्ष्मीस्तान् निर्दिशामि लक्ष्मीस्तान् निर्दिशामि लक्ष्मीस्तान् निर्दिशामि इदमहंया त्वयि पतिघ्न्यलक्ष्मीस्तान् निर्दिशामि
मित्रोऽसि इदमहय्या या त्वयि पतिघ्यलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि इदमहय्या त्वयि पतिघ्यलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि इदमहय्या त्वयि पतिघ्यलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि अघोरचक्षुरपतिघ्यधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसोर्देवकामाः यो नाशन्नो भवद्विपदे चतुष्पदे इदमहय्या त्वयि पतिघ्यलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सवितुः सुव अघोरचक्षुरपतिघ्नेऽधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसोर्देवकामास्यो नाशन्नो भवद्विपदे चतुष्पदे इदमहय्या त्वयि पतिघ्यलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि प्रसुग्मन्ता धियसानस्य सक्षिणि वरेभिर्वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति अनक्षरारुभवः सन्तु पन्थायेभिः सखायो यन्ति नो वरेयम् समर्यमा सम्भगो नो निनीयात् सञ्जास्पत्यगुं सुयममस्तु देवाः अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सवितुः सुव अघोरचक्षुरपतिघ्नेऽधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसोर्देवकामास्यो नाशन्नो भवद्विपदे चतुष्पदे इदमहय्या त्वयि पतिघ्यलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि प्रसुग्मन्ता धियसानस्य सक्षिणि वरेभिर्वरागुम् वरागुम् अभिषु प्रसीदत अस्माकमिन्द्र उभयं जुजोषति यत् सौम्यस्यान्धसो बुबोधति अनक्षरारुभवः सन्तु पन्थायेभिः सखायो यन्ति नो वरेयम् समर्यमा सम्भगो नो निनीयात् सञ्जास्पत्यगुं सुयममस्तु देवाः अभ्रातृघ्नीं वरुणापतिघ्नीं बृहस्पते इन्द्रापुत्रघ्नीं लक्ष्म्यन्तामस्यै सवितुः सुव अघोरचक्षुरपतिघ्नेऽधिशिवा पशुभ्यः सुमनाः सुवर्चाः जीवसोर्देवकामास्यो नाशन्नो भवद्विपदे चतुष्पदे इदमहय्या त्वयि पतिघ्नलक्ष्मीस्तान् इदमहय्या त्वयि पतिघ्न्यलक्ष्मीस्तान् निर्दिशामि इदमहय्या त्वयि पतिघ्नलक्ष्मीस्तान् निर्दिशामि मित्रोऽसि हरिः ॐ